सुमुषैकदन्तश्च कपिलो गजकर्णकः लम्बोदर्शविकटो विघ्ननाशो गणाधिपाम् धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननाः द्वादशैतानि नामानि य पठेत् श्रवणदयाभिः विद्यारम्भे विवाहेच्च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे चैव विघ्नस्तस्य न जायते सर्वमङ्गलमाङ्गल्ये शिवे शरवार्थसाधिके शरण्ये त्र्यम्बके गौरी कात्यायने नमोऽस्तुते नमो देवे महादेवे शिवाय सततं नमः नमः प्रकृते भद्राय नियता प्रणतास्मात् प्रथमः शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कुष्माण्डेति चतुर्थकं पंचमं स्कन्दमातेति षष्ठं कात्यायनेति च सप्तमं कालरात्रि च महागौरजी चाष्टमं नवं सिद्धिदात्री च नवदुर्गः प्रकेतिकाः उक्तानि तानि नामानि ब्रह्मणैव महात्मना सर्वतः सर्वकारेषु नास्ति तेषां मङ्गलम् येषां हृदयस्तु भगवान् मङ्गलायतनं शिव तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव गौरी पदे देवं समर्पयामि लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयाः येषां गौरीवर शम्भोहृदयस्थो महेश्वर विश्वेश्वर गुरुदेव सर्वेश्वर महेश्वराणां सरस्वती प्रणमाद्यो सर्वकार्यार्थसिद्धये अभिसिद्धार्थसिद्धर्थ पूजते सुरासुरे सर्वविघ्नोपहरतस्मै गणाधिपतये नमः।